परिचयः आरम्भः आरम्भे परिचयः भवति किल अतः मम नाम कार्तिकेयः भवतः नाम किम् भवतः नाम किम् मम नाम शेखरमूर्ति भवत्याः नाम किम् भवतः नाम किम् भवत्याः नाम किम् मम नाम पुरुषः वदति मम नाम सुन्दरेशः मम नाम गोविन्दः महिला वदति मम नाम पार्वती मम नाम पूर्णा मम नाम वसन्ता मम समानं भवतः नाम किम् भवत्याः नाम किम् भवत्याः नाम किम् मम नाम विजयलक्ष्मी भवतः नाम किम्